നമസ്തേ പ്രിയ പ്രേക്ഷകാः അത്ര കല്യാണവർമ്മണ രചിതസാരാവലി ഗ്രന്ഥാത് സമുദ്ധൃതः പാഠഭാഗः അഹമത്ര പഠാമി 18 അധ്യായാത് സമുദ്രതः പ്രഥമശ്ലോകः एष अध्यायश्च सविशदं पञ्चग्रहाणां योगः एव विशदीकरोति। पञ्चग्रहाणां योगः अत्र पञ्चग्रहयोगे आगताः ग्रहाः के भवन्ति इति भवन्तः जानन्तु। अत्र द्वौ पापग्रहौ आदित्य कुजौ, त्रयः शुभग्रहाश्च चन्द्रः चन्द्रपुत्रः बुधः गुरुश्च। एतेषां ग्रहाणां योगे जातः नरः कीदृशः भवति इति आचार्यः स्पष्टतया अत्र विशदीकरोति। आदौ भवन्तः सर्वे श्लोकमिदं पठन्तु। दुःखी बहुप्रपञ्चो जायाविरहेण तापितशरीरः भवति पुमान् एकस्थैः रवीन्दुकुजजीव चन्द्रसुतैः। अत्र श्लोकेऽस्मिन् जातः नरः दुःखी भवति, दुःखमस्य अस्ति इति दुःखी भवति, सः दुःखभाग् भवेत्, सः दुःखितः भवति सदा इत्यर्थः। पुनः सः बहुप्रपञ्चः भवति, बहवः प्रपञ्चाः यस्य सः बहुप्रपञ्चः, सः बहुकार्यकर्ता भवति इत्यर्थः। बहूनां कार्येषु सः निमग्नः अस्ति, सः बहुकार्यकर्ता भवति। पुनः सः जायाविरहेण तापितशरीरः अस्ति, स्वस्य जायायाः विरहेण तापितः शरीरः यस्य सः तापितशरीरः, सः स्वभार्याविरहेण तप्तगात्रः भवति इत्यर्थः। अत्र योगः समीचीनयोगः न भवति। अत्र योगेऽस्मिन् फलविषये असमीचीनत्वमेव दृश्यते। अतः पञ्चग्रहाणां योगे जातः जनः अस्य नरस्य जीवित अनुभवः सुखकरं न भवति इति आशयः। धन्यवादः।